वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः अद्य नवाह्निक महाभाष्ये अष्टमाह्निके नपदान्तद्विर्वचनवरे इति सूत्रस्थान् अवशिष्टान् अंशान् तथा द्विर्वचनेचि इति सूत्रस्य व्याख्यानम् अंशद्वयं पाठयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति क्विलुगुपधात्व चङ्परनिह्रासकुत्वेषु उपसङ्ख्यानम् इति वार्तिकं व्याख्यायते। तत्र प्रथमः अंशः उपधात्वनिमित्तककार्ये स्थानिवत्वं नास्ति इति। पिपठीः, पिपठिष्, पिपठिष, ततः पिपठीः, र्वोरुपधाया दीर्घयिकः, दीर्घे पिपठीः इति रूपम्। अत्र अल्लोपस्य यदि स्थानिवत्वं तर्हि दीर्घः न भवेत्। अतः उपधात्वनिमित्तककार्ये स्थानिवत्वं नास्ति इति एकं प्रयोजनं दर्शितम्। परन्तु दीर्घविधौ न स्थानिवत् इत्यनेनैव गतार्थं भवति तन्निरस्तं। ततः सौरि इत्युदाहरणं प्रदर्शितं। तदपि यलोपविधिं प्रति न स्थानिवत् तेनैव अन्यथा सिद्धं भवति इति। अन्ते पारिखीयः इति उदाहरणं प्रदर्शितम्। द्वितीयः अंशः चङ्परनिह्रासे न स्थानिवत्, चङ्परनिह्रासे न स्थानिवत् स्थानिवद्भावः न भवति। अवीवदत् वीणां परिवादकेन। अत्र वाद् ये नौ चङ्युपधाया ह्रस्वः ह्रस्वः कर्तव्यः। प्रथमनिचः स्थानिवत्वे तेन व्यवधानात् ह्रस्वो न भवति। अतः स्थानिवत्व निषेधः। तत्रैव उपधात्वनिमित्तककार्ये उपधात्वनिमित्तककार्ये इत्यस्य स्थाने प्रत्ययनिमित्तकविधौ इति विशेषोऽपि तत्र उक्तः। तृतीयः अंशः कुत्वे च न स्थानिवत्, कुत्वे कर्तव्ये स्थानिवत्वं नास्ति। अर्कः अर्चधातोः चुरादि निजन्तात् कर्मणि घञ् निचः लोपः। नेर्लोपस्य स्थानिवत्वे अत्र चकारान्तम् अङ्गं न भवति इति कुत्वं न सिद्ध्येत्। अतः स्थानिवत्वनिषेधः। चतुर्थः अंशः पूर्वत्रासिद्धे च न स्थानिवत् इति। पूर्वत्रासिद्धीये कर्तव्ये स्थानिवद्भावः न प्रवर्तते इति। तस्य प्रयोजनानि उक्तानि। सलोपे कर्तव्ये स इत्यस्य अंशस्य यः लोपः नाम अकारस्य लोपः तस्य स्थानिवत्वं नास्ति इति। एवं रीत्या तस्य उदाहरणानि प्रदर्शितानि। पञ्चमः अंशः द्विर्वचनेचि इति सूत्रस्य व्याख्यानम्। द्वित्वनिमित्ते अचि अजादेशः स्थानिवद् भवति। अयमर्थः कथं लभ्यते इति। यदि अनेन सूत्रेण कार्यस्य अतिदेशः स्यात् तर्हि चक्रे इत्यत्र अभ्यासरूपं न सिद्ध्येत् इति दोषः उक्तः। अतः अत्र कार्यातिदेशः न, किन्तु रूपातिदेशः
इति अन्तिमः अंशः द्विर्वचनेचि इति अज्ग्रहणेन रूपातिदेशः ज्ञाप्यते। एते अंशाः अस्य पाठ्यांशस्य एते अंशाः अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः। किं वार्तिकं व्याख्यायते? क्वि लुगुपधात्व चङ्परनिह्रासकुत्वेषु उपसङ्ख्यानं क्वौ लुप्तं न स्थानिवत् अथवा क्वौ विधिं प्रति न स्थानिवत् इति अंशद्वयम् एवं लुकिनस्थानिवत् एतत् सर्वं पूर्वत्र व्याख्यातं वर्तते। इदानीम् उपधात्वनिमित्तककार्ये कर्तव्ये स्थानिवत्वं नास्ति इति। अस्य किम् उदाहरणं प्रदर्शितं वर्तते? पिपठीः। पठितुमिच्छति पिपठिषति। पिपठिष ततः क्विप्रत्ययः अल्लोपः पिपठिष्। तत्र किं वक्तव्यं? र्वोरुपधायादेर्घयिकः दीर्घे पिपठीषु ऋत्वे विसर्गे पिपठीः इति रूपं साधनीयं। परन्तु यदि तत्र अल्लोपस्य स्थानिवत्वं स्यात् तर्हि पिपठिष् उपधात्वाभावेन र्वोरुपधायादीर्घयिकः इकारस्य उपधात्वाभावेन तत्र दीर्घः न सिद्ध्येत्। अतः स्थानिवत्वप्रतिषेधः। एवं प्रयोजने प्रदर्शिते नैतत् प्रयोजनम् इति प्रयोजनं प्रत्याख्यातम्। अर्थात् इदम् उदाहरणम् अन्यथा सिद्धम्। दीर्घे कर्तव्ये न स्थानिवदित्युक्तं न पदान्तद्विर्वचन वरे यलोपस्वर सवर्णानुस्वार दीर्घ दीर्घविधौ स्थानिवत्वं नास्ति। तेनैव सिद्धत्वेन एतत् एतस्य प्रयोजनं नास्ति इति। एवं स्थिते अन्यदुदाहरणं प्रदर्शितम्। सौरी सूर्यः देवता अस्य सौर्य अन्नन्तत्वात् ङेप् सौर्य आ ई उभयोः अकारयोः लोपः अनन्तरं यकारस्य लोपः। अत्र यदि अल्लोपस्य स्थानिवत्वं स्यात् तर्हि यकारलोपः न सिद्ध्येत्। अतः उपधात्वनिमित्तककार्ये स्थानिवत्वं नास्ति इति प्रदर्शितं। परन्तु एतदपि अन्यथा सिद्धं। यलोपविधिं प्रति न स्थानिवत् इति। अतः इदमपि प्रयोजनं न। तर्हि अन्यत् प्रयोजनं प्रदर्श्यते। पारिखीयः परिखा। तत्र अदूरभवश्च अन्प्रत्यये ततः पारिखीयः पारिख। तत्र खोपधत्वेन वृद्धादकेकान्तखोपधात् इति छप्रत्ययः तत्र कार्यः। यदि आलोपस्य स्थानिवत्वं स्यात् खोपधत्वं नास्ति। छप्रत्ययः न सिद्ध्येत्। अतः स्थानिवत्वनिषेधः। द्वितीयः अंशः चङ्परनिर्ह्रासे स्थानिवत्वनिषेधः वक्तव्यः। अवीवदत् वीणां परिवादकेन निजन्तात् निच् वदधातोः एकः निच्। ततः पुनः प्रेरणायाम्
अन्यः निच् प्रत्ययः। ततः लुङ् अवीवदत् नाम वद् इ एवं स्थिते उपधावृद्धौ वाद्। अत्र नौ चङ् ह्रस्वः इति सूत्रेण ह्रस्वः कार्यः। परन्तु प्रकृते प्रथमनिचः स्थानिवत्वं यदि स्यात् तर्हि ह्रस्वः न भवेत् तेन व्यवधानात्। तत्र सन्दर्भे उक्तं नैतत् प्रयोजनं कुतः उपधात्वविधिं प्रति न स्थानिवत् तेनैव सिद्ध्यते इत्युक्तौ तत्र उक्तम् उपधात्वनिमित्तकप्रत्ययविधौ न स्थानिवत् इति वक्तव्यं। तस्य परमं प्रयोजनं पठयति पटुमाचष्टे पठयति। उपधात्वनिमित्तकप्रत्यय विधित्वाभावेन अत्र स्थानिवत्वनिषेधः न प्रवर्तते। कुत्र? पठयति। टिलोपस्य स्थानिवत्वाभावेन उपधावृद्धिः न भवति इति। अन्यः अंशः कुत्वेचन स्थानिवत् अर्कः अर्चधातोः निजन्तात् चौराधिक निच् कर्मणि घञ्। अत्र कुत्वे कर्तव्ये निलोपस्य स्थानिवत्वनिषेधः। ततः पूर्वत्रासिद्धे च न स्थानिवत् पूर्वत्रासिद्धीये कर्तव्ये स्थानिवत्वं नास्ति। तस्य उदाहरणानि प्रदर्शितानि। पुनः तस्य अपवादः प्रदर्शितः। तस्य दोषः संयोगादिलोप लत्वनत्वेषु इति। एतानि पाठ्यांशे विव्रियन्ते। अन्तिमः अंशः द्विर्वचनेचि इति सूत्रस्य व्याख्यानम्। पूर्वस्मिन् पाठ्यांशे क्वौ लुप्तं न स्थानिवत् लुकि न स्थानिवत् इति अंशद्वयं तत्र प्रदर्शितं वर्तते। इदानीं क्वि लुक् उपधात्वनिमित्तककार्ये कर्तव्ये स्थानिवत्वनिषेधः। एकम् उदाहरणं प्रदर्श्यते। पिपठीः पिपठिषतेः नाम पठितुमिच्छति पिपठिषति। पिपठिष ततः क्विप्रत्ययः। अतो लोपः आर्धधातुकोपदेशकाले यः अकारः तस्य अकारस्य लोपः। अल्लोपे पिपठिष् रोरुपधाया दीर्घयिकः पिपठीः इति रूपम्। अत्र दीर्घः न सिद्ध्येत्। कुतः? यदि पिपठिष अल्लोपस्य स्थानिवत्वं स्यात् उपधायाः इकः इत्युच्यते। यदि इकः उपधात्वं नास्ति तर्हि दीर्घः न सिद्ध्येत्। अतः स्थानिवत्वनिषेधः। ततः उच्यते एतत् अन्यथा सिद्धम् अतः नैतत् प्रयोजनं। कुतः? न पदान्तद्विर्वचनवरे यलोपस्वर सवर्णानुस्वार दीर्घविधिं प्रति न स्थानिवत् तेनैव सिद्धत्वात् एतत् अस्य उदाहरणं भवितुं नार्हति इति। ततः उच्यते सौरी सूर्यः देवता अस्य अस्याः देवतार्थे अन् प्रत्ययः। अन्नन्तत्वात् ङीप् सौर्य आ ई ईकारन्निमित्तीकृत्य अणः अकारस्य लोपः। अणं निमित्तीकृत्य सौर्य इत्यत्र अकारस्य लोपः। इदानीं सौर्यु ई यकारलोपः कर्तव्यः। केन सूत्रेण? सूर्यतिष्यागस्य मत्स्यानां य उपधायाः इति।
यदि अल्लोपयोः स्थानिवत्वं स्यात् तर्हि उपधात्वाभावेन यलोपः न सिद्ध्येत् इति। एतदपि अन्यथा सिद्धं। कुतः? यलोपविधिं प्रति न स्थानिवत् तेनैव सिद्ध्यति इत्युक्तौ अन्यत् प्रयोजनं प्रदर्शयति। पारिखीयः, परिखायाः अदूरभवः देशः, परिखाशब्दात् अदूरभवश्च इति सूत्रेण अण् प्रत्ययः। पारिखः परिखा अ यस्येति च आकारलोपे पारिखः आदिवृद्धौ पारिखः। ततः भवाद्यर्थे पारिखशब्दात् वृद्धादकेकान्तखोपधात् खोपधः भवति। अतः छप्रत्यये पारिखीयः इति रूपम्। यद्यत्र आलोपस्य स्थानिवत्वं स्यात् तर्हि खोपधत्वं न स्यात्, छप्रत्ययः न सिद्ध्येत्। अतः स्थानिवत्वनिषेधात् खोपधत्वेन छप्रत्ययः सिद्ध्यति। चङ्परनिर्ह्रासस्य उदाहरणं वादितवन्तं प्रयोजितवान् अवीवदत् वीणां परिवादकेन। अवीवदत् निजन्तात् निच्, ततः लुङि अवीवदत् नाम च्लेः चङ् चङि द्वित्वम्। अत्र निचि कृते उपधावृद्धौ वाद् इ एवं स्थिते नौ चङ्युपधाया ह्रस्वः कर्तव्यः। परन्तु तत्र निलोपस्य यदि स्थानिवत्वं स्यात् नाम प्रथमनिचः लोपः कृतः, तस्य यदि स्थानिवत्वं तर्हि तेन व्यवधानात् नौ चङ्युपधाया ह्रस्वः इति सूत्रेण ह्रस्वः न भवेत् इति। तत्र उच्यते एतत् प्रयोजनं न। कुतः? उपधात्वविधिं प्रति न स्थानिवत् तेनैव सिद्ध्यति इति। एवं स्थिते उच्यते उपधात्वविधिं प्रति न स्थानिवत् इत्युक्तं तस्य स्थाने उपधात्वनिमित्तक प्रत्ययकर्मक विधौ स्थानिवत्वं नास्ति इति। उपधात्वनिमित्तक प्रत्यय विधौ प्रकृते कुत्र अवीवदत् उपधात्वनिमित्तक प्रत्ययकर्मक विधिः न। ह्रस्वः प्रत्ययविधिर्वा नास्ति। अतः उपधात्वविधौ न स्थानिवत् इत्यनेन निर्वाहः न भवति। पारिखीयः अत्र खोपधत्वं स्वीकृत्य छप्रत्ययः क्रियते। अतः उपधात्वनिमित्तक प्रत्ययकर्मक विधिः पारिखीयः भवतु नाम। एवं रीत्या उपधात्वविधिं प्रति न स्थानिवत् इत्यस्य स्थाने उपधात्वनिमित्तक प्रत्ययविधौ न स्थानिवत् इति कथनस्य किं परमं प्रयोजनम् इत्युक्तौ पठयति पटुमाचष्टे। पटुशब्दात् तत्करोति तदाचष्टे निच् प्रत्ययः। पटु इ नाविष्टवत् इष्टवद्भावेन टिलोपः पट् इ। अत्र अत उपधायाः इति सूत्रेण उपधावृद्धिः प्राप्नोति। स्थानिवत्वनिषेधात् अत्र उपधात्वनिमित्तक प्रत्ययकर्मक विधौ स्थानिवत्वनिषेधः। प्रकृते
పఠయతి ఇత్యత్ర ఉపధాత్వనిమిత్తక ప్రత్యయకర్మక విధానం నాస్తి. తత్ర కిం విధీయతే ఉపధావృత్తిః. ఏవంచ ఉపధాత్వనిమిత్తక ప్రత్యయకర్మక విధేరభావేన స్థానివత్వ నిషేధः న ప్రవర్తతే, కింటు స్థానివత్వాత్ ఉపధావృద్ధేః ఆపత్తిః నాస్తి. అన్యః కుత్వేచన స్థానివత్ ఇతి. తస్య ఉదాహరణం అర్కః అర్చ్యతే. అర్చ్యధాతోః చురాది నిజంతాత్ కర్మణి గై ప్రత్యయః. నేః లోపః. నేరనిటి అర్చ్ అ చజోః కుఘిన్యతోః కుత్వం అర్కః ఇతి రూపం. యది అత్ర నిలోపస్య స్థానివత్వం స్యాత్ చకారాంతం అంగం న భవతి, కుత్వం న ప్రాప్నుయాత్, కుత్వం న భవేత్. అయం దోషః. అతః కుత్వే చ న స్థానివత్ ఇత్యుక్తం. కుత్వే కర్తవ్యే స్థానివత్వ నిషేధేన నిలోపస్య స్థానివత్వం నాస్తి, చకారాంతం అంగం భవతి. చజోరితి సూత్రేణ కుత్వం సిద్ధ్యతి. ఏవంచ అర్కః ఇతి రూపం సిద్ధ్యతి. పూర్వత్రాసిద్ధే చ న స్థానివత్. పూర్వత్రాసిద్ధీయే కర్తవ్యే స్థానివత్వం నాస్తి ఇతి. అయమన్యః అంశః. పూర్వత్రాసిద్ధీయే కర్తవ్యే నామ త్రైపాదికే కార్యే కర్తవ్యే ఇతి. ఏకం ఉదాహరణం అదుగ్ధ సలోపే కర్తవ్యే సస్య అంత్యలోపః తస్య స్థానివత్వం నాస్తి ఇతి. కిం ప్రయోజనం? దుహధాతోః లుంగ్ ప్రథమపురుషైకవచనం. చిలేః శల ఇగుపధాదనిటచ్ సహ సాదేశః అధుక్షత్ ఇతి రూపం. తత్ర లుగ్వా దోహ దేహ లేహ గుహాం ఆత్మనేపదే దంత్యే సలోపః. లుగ్వా దోహ దేహ లీహ గుహాం ఆత్మనేపదే దంత్యే అనేన సలోపః సస్య లోపః వికల్పేన. తదనీం అదుః త లంగి ప్రథమపురుషైకవచనే యథా అదుగ్ధ ఇతి వర్తతే తద్వత్ అత్రాపి అదుగ్ధ. హకారస్య ఘత్వం, తకారస్య ధత్వం, ఘకారస్య జస్త్వం అదుగ్ధ ఇతి రూపం. అత్ర పూర్వత్రాసిద్ధీయే న స్థానివత్ ఇత్యుక్తం. పూర్వత్రాసిద్ధీయే కర్తవ్యే న స్థానివత్ ఇతి. ప్రకృతే అదుః సా త్ సా నామ సాదేశః. ఏవం స్థితే లుగ్వా దుహదిహ తత్ర లుక్ ఇతి మాస్తు. కథం వర్తతే? వా దుహదిహ ఏవమేవ వర్తతే. సస్య సస్యలోపః భవతి. సస్యలోపః ఇత్యుక్తౌ స ఇత్యస్య అంత్యస్య లోపః భవతి అలోంచ్య పరిభాషయ. అకారస్య లోపః. అదుః స్ త జలోఝలి జలః పరస్య సస్య లోపః అదుః త. అనంతరం ఘత్వాదికం ఇష్టం సిద్ధ్యతి. అతః లుగ్రహణం మాస్తు ఇతి. యది సాంత్యస్య నామ అల్లోపస్య స్థానివత్వం స్యాత్ తదానీం జలోఝలీతి సలోపః న భవేత్. లుగ్రహణం కర్తవ్యం. అతః పూర్వత్రాసిద్ధే న స్థానివత్ ఇత్యుక్తత్వేన అత్ర స్థానివత్వాభావేన జలోఝలి ఇచ్చనేనైవ సలోపస్య సిద్ధత్వాత్ లుగ్వా దుహదిహ ఇతి సూత్రే
लुग्रहणस्य आवश्यकता नास्ति। इदं लाघवम्। अन्यत् प्रयोजनम् आदेः दस्य भष्भावे आकारलोपः स्थानिवत् न भवति इति। किमुदाहरणं? धत्ते दुधाय धारणपोषणयोः धा धातुः लट् थास् प्रत्ययः थासस्य धा से शप् शपः श्लु जुहोत्यादि प्रकरणे वर्तते। अतः दधा से ततः श्नाभ्यस्तयोरातः इति सूत्रेण आकारलोपः। आकारलोपे दधः तथोश्च भष्भावेन दकारस्य धकारः। अनन्तरं जस्त्वं चर्त्वं धत्से इति रूपम्। अत्र आलोपस्य यदि स्थानिवत्वं स्यात् तर्हि दधा एवमेव वर्तते। तदानीं झषन्तत्वं नास्ति। तर्हि दधः तथोश्च भष्भावः न स्यात्। अन्यत् प्रयोजनं हलो यमां यमि लोपे कर्तव्ये न स्थानिवत् इति। किमुदाहरणम्? आदित्यः अदितेः अपत्यम् आदित्यः। ततः देवतार्थे पुनः दित्यदित्यादित्य इति सूत्रेण ण्यप्रत्ययः। आदित्य य अल्लोपः आदित्य य हलो यमां यमि लोपः यकारस्य लोपः कर्तव्यः। यदि अल्लोपस्य स्थानिवत्वं तर्हि यलोपः न भवेत्। अतः पूर्वत्रासिद्धे न स्थानिवत् इत्युक्तत्वेन स्थानिवत्वनिषेधात् हलो यमां यमि लोपः सिद्ध्यति। अन्यः अंशः उच्यते संयोगान्तलोप प्रभृतिषु अल्लोपनिलोपौ स्थानिवन्न भवतः। संयोगान्तलोपादिषु अल्लोपः निलोपो वा स्थानिवत् न भवति। अल्लोपस्य स्थानिवत्वं नास्ति, एवमेव निलोपस्यापि स्थानिवत्वं नास्ति। किमुदाहरणं? पापत्तिः पच धातोः धातोरेकाचो यङ् यङन्तात् पापच्य नाम संयङोः द्वित्वादिकं कृतं। ततः तिच् प्रत्ययः पापच्य ति। एवं स्थिते अल्लोपः पापच् य ति यलोपः पापच् कुत्वे पापक्तिः इति रूपम्। अत्र अल्लोपः कृतः, तस्य यदि स्थानिवत्वं स्यात् यलोपः न भवेत्। अतः स्थानिवत्वनिषेधात् यलोपः ततः कुत्वम्। अन्यदपि प्रयोजनं वर्तते। न पदान्तद्विर्वचन इति सूत्रे द्विर्वचनादीनि न कर्तव्यानि। तेषाम् आवश्यकता नास्ति। तेषां सर्वेषां पूर्वत्रासिद्धीयत्वेन पूर्वत्रासिद्धेन स्थानिवत् इत्यनेनैव गतार्थत्वात् वरेयलोपस्वरवर्ज्यं द्विर्वचनादीनि न कर्तव्यानि इति अपरं लाघवं वर्तते। अन्यः अंशः पूर्वं किमुक्तं? पूर्वत्रासिद्धेन स्थानिवत् इत्युक्तं। तस्य अपवादः उच्यते। तस्य दोषः संयोगादिलोप लत्वणत्वेषु। तस्य दोषः कस्य? पूर्वत्रासिद्धेन स्थानिवत् इत्यस्य अपवादः। संयोगादिलोपे कर्तव्ये लत्वे कर्तव्ये अणत्वे च कर्तव्ये स्थानिवत्वस्य पुनः प्रसवः। स्थानिवत्वनिषेधस्य अपवादः।
స్థానివత్వస్య ప్రతిప్రసవః. కాక్యర్థం కాకీ అర్థ యనాదేశः కృతः. కాక్యర్థ అత్ర స్కో సంయోగాద్యోరంతే చ కాక్యర్థం ఇత్యత్ర కకారలోపः ప్రాప్నోతి. వాస్యర్థం ఇత్యత్ర సకారలోపः ప్రాప్నోతి. ఇదానీం యనాదేశస్య స్థానివత్వాత్ స్కో సంయోగాద్యోరంతే చ ఇతి సూత్రేణ సకారస్య కకారస్య వా లోపాపత్తిః నాస్తి. లత్వస్య ఉదాహరణం నిగాళ్యతే. నిపూర్వాత్ గృ ధాతోః నిచ్ తతః నిగారి కర్మణి యక్ నిగారి నేహ లోపః నిగార్యతే. ఏవం స్థితే నిలోపస్య స్థానివత్వేన అచి విభాషా ఇతి రేఫస్య లత్వం సిద్ధ్యతి నిగాల్యతే ఇతి. ణత్వస్య ఉదాహరణం మాషవపని. మాషవపని వపనీతి కథం. వపధాతోః ల్యుడంతాత్ ङीप् వపన ఈ అల్లోపః మాషానాం వపని మాషవపని ఇతి. మాషవపని ఇత్యత్ర ప్రాతిపదికాంతనుం విభక్తిషు చ ఇతి సూత్రేణ ణత్వం ప్రాప్నోతి ప్రాతిపదికాంతత్వాత్ నకారస్య. ఇదానీం అల్లోపస్య వపన ఇత్యత్ర అల్లోపः కృతः. తస్య స్థానివత్వే ప్రాతిపదికాంతత్వాభావేన అణత్వాపత్తిః నాస్తి. ద్విర్వచనేచి इति सूत्रस्य व्याख्यानं क्रियते. द्विर्वचने अचि स्थानिवदादेशो नल्विधौ इति अतिदेशसूत्रम् एकम्. अल्विध्यर्थम् अचः परस्मिन् पूर्वविधौ इति द्वितीयं सूत्रम्. परनिमित्तः अजादेशः स्थानिवत् स्यात्. कदा पूर्वस्य विधौ कर्तव्ये. यदि पूर्वस्य विधिः नास्ति अजादेशः भवति तत्रापि स्थानिवत्वम् अपेक्ष्यते. तदर्थं द्विर्वचनेचि इति सूत्रम् आरब्धम्. द्वित्वनिमित्ते अचिपरे अजादेशः स्थानिवत् भवति इति. किम् उदाहरणं? चक्रे क्रीधातोः लिट् प्रथम पुरुषैकवचनं तप्रत्ययस्य लिटस्थजयोरेशिरेच् येष् आदेशः. कृ ये यनादेशः कृ ये हलन्तः भवति. कृ ये. एवं स्थिते एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य लिटि धातोरनभ्यासस्य. इदानीं कृ एकास्त्वं नास्ति तर्हि द्वित्वं न भवेत्. यनादेशस्य स्थानिवत्वं कार्यम्. अचः परस्मिन् इति सूत्रेण स्थानिवत्वं न सिद्ध्यति. कुतः? पूर्वस्य विधौ कर्तव्ये एव स्थानिवत्वं. द्वित्वम् इद पूर्वपरसमुदायविधिः भवति. अतः अत्र अचः परस्मिन् इति सूत्रेण निर्वाहः न भवति. द्विर्वचनेचि द्वित्वनिमित्ते अचि अजादेशः स्थानिवत् भवति इति. अत्र पुनः संशयः भवति. अनेन सूत्रेण कार्यम् अतिदिश्यते वा रूपम् अतिदिश्यते वा? नाम स्थानिनि सति यत् कार्यं तस्य कार्यस्य अतिदेशो वा स्थानिनि यद् रूपं तस्य रूपस्य अतिदेशो वा इति. यदि कार्यातिदेशः तर्हि कृ अतुस् नाम क्रीधातोः लिट् प्रथमपुरुष द्विवचनं
द्विवचने तस् प्रत्ययः तसः अतुस् परस्मैपदानां नलतुस् अतुस् आदेशः कृ अतुस् एवं स्थिते यणादेशः कृ अतुस् तर्हि इदानीम् इति कार्यस्य अतिदेशः इदानीं कृ अतुस् द्वित्वं न प्राप्नोति एकाच्कत्वाभावात् अज्रहितः भवति अतः द्विर्वचने चेति सूत्रेण यदि कार्यस्य अतिदेशः तर्हि स्थानिनि सति यणादेशः इदानीं कृ इत्यस्यापि यणादेशः भवति भवतु नाम तथापि अभ्यासरूपं न सिद्ध्येत् चक्रतुः च इति अभ्यासरूपं न सिद्ध्येत् अयं दोषः अतः अत्र कार्यातिदेशपक्षे दोषः वर्तते अतः कः पक्षः ग्राह्यः रूपातिदेशपक्षः ग्राह्यः कृ अतुस् स्थानि रूपं नाम कृ रूपम् अतिदिश्यते चक्रतुः इति अभ्यासरूपं सिद्ध्यति अत्र रूपातिदेशस्य द्विर्वचने चि इति सूत्रस्थम् अज्ग्रहणं ज्ञापकम् अज्ग्रहणं किमर्थं कृतं जेघ्रीयते देध्मीयते अचिकिं जेघ्रीयते इत्युक्तम् अर्थात् घ्राधातोः जेघ्रीयते घ्राय नाम अत्र कः क्रियते धातोरेकाचो हलादेः क्रियासमभिहारे यङ् यङ् प्रत्ययः कृतः संयङोः द्वित्वं कार्यं ततः पूर्वम् ईघ्राध्मोः घ्रा इत्यस्य ईत्वं प्रवृत्तं घ्रीय एवं स्थिते यदि कार्यातिदेशः स्यात् तर्हि घ्रा इत्यस्य कार्यं घ्री इत्यस्य अतिदिश्यते तेनैव अतिदिश्यते किल घ्रा इत्यस्य कार्यं घ्रा इत्यस्य कार्यं घ्री इत्यस्य केवलं द्वित्वस्य अतिदेशः कार्यस्य अतिदेशः एवञ्च घ्री इत्यस्यैव द्वित्वं जेघ्रीयते इति रूपं सिद्ध्यति तदर्थं कृतम् अज्ग्रहणं व्यर्थं स्यात् अज्ग्रहणं व्यर्थं सत् किं ज्ञापयति रूपातिदेशपक्षं ज्ञापयति तेन रूपातिदेशे घ्रा इत्यस्य द्वित्वं स्यात् कुतः घ्री या एवं स्थिते स्थानिनि यद्रूपं तद्रूपस्य अतिदेशः स्यात् तर्हि घ्री इत्यस्य घ्रा इति रूपं स्यात् तर्हि घ्रा इत्यस्य द्वित्वं स्यात् तदानीं जाग्रायते इति अनिष्टरूपापत्तिः तद्वारणाय अज्ग्रहणं कृतम् इत्थम् अज्ग्रहणं रूपातिदेशपक्षस्य ज्ञापकं भवति समाप्तम्।